अभंगुरु तनुत्विषां बलयिता सतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। प्राचीनानां काव्यप्रकाशकारादीनां काव्यलक्षणं यत् वर्तते तस्य खण्डनं रसगंगाधरे कृतम्। खण्डन ग्रंथः कः इति विचार्यमानम् अस्ति। प्राचीनैः शब्दार्थौ काव्यम् उक्तम्। शब्दार्थ युगले काव्य शब्दस्य शक्तिः अस्ति इति ते स्वीकुर्वन्ति, किन्तु पंडितराजेन कथ्यते यत् काव्य शब्दस्य शक्तिः शब्दार्थ युगले वर्तते इत्यत्र किमपि प्रमाणं नास्ति। व्यवहार प्रमाणेन काव्य शब्दस्य शक्तिः शब्द विशेषे सिद्ध्यति। एवं शब्द विशेषः एव काव्य पदार्थः स्वीकरणीयः। एवं वेद पुराणादीनामपि लक्षणं वक्तव्यम्। वेदः अपि शब्द विशेषः, पुराणमपि शब्द विशेषः एव वर्तते। अतएव अपौरुषेयं वाक्यं वेद इति उक्तम् अस्ति। एतत् सर्वं गतदिने विचारितं यत् शब्दार्थ युगले काव्य शब्दस्य शक्तिः नास्ति। ग्रंथे वर्तते तत् एवं शब्द विशेषस्यैव काव्य पदार्थत्वे सिद्धे तस्य एव लक्षणं वक्तुं युक्तं वर्तते, न तु स्वकल्पितस्य काव्य पदार्थस्य। ऐसा एव च वेद पुराणादि लक्षणेषु अपि गतिः अस्ति। अन्यथा तत्रापि वेद पुराणादिषु अपि इयं दुर्वस्था स्यात्। यतो हि तत्रापि व्यवहारः भवति। वेदः श्रुतः किन्तु तस्य अर्थः न ज्ञातः। वेदात् अर्थः अवगम्यते। एवमादिभिः व्यवहारैः यदि वेदादि शब्दानां शब्द विशेषे एव शक्तिः न स्वीक्रियते तदा व्यवहार विरोध रूपा दुर्वस्था स्यात्। तत्रापि इयं दुर्वस्था स्यात् इति यः ग्रन्थः वर्तते तत्पर्यन्तं पूर्वदिने विचारितम्। अग्रिमः ग्रन्थः अस्ति यत्तु आस्वादोद्बोधकत्वम् एव काव्यत्व प्रयोजकम् तच्च शब्दे चार्थे च अविशिष्टम्
इति याहुः। केचन इति याहुः एवं वदन्ति। किं वदन्ति? आस्वादोद्बोधकत्वं रसाभिव्यंजकत्वं यथा शब्दे वर्तते तथा अर्थेपि वर्तते। कदाचित् अर्थविशिष्टः शब्दः रसस्य व्यंजकः भवति, कदाचित् तु शब्द विशिष्टः अर्थः। एवं अर्थे शब्दे च आस्वादस्य उद्बोधकत्वं रसास्वादस्य व्यंजकत्वं शब्दे अर्थे च अविशिष्टं वर्तते, समान रूपेण वर्तते। अतः आस्वादोद्बोधकत्वम् एव काव्यत्वस्य प्रयोजकं वर्तते। काव्यत्वं तत्र भवति यत्र आस्वादोद्बोधकत्वं भवति। आस्वादोद्बोधकत्वं शब्देपि वर्तते एवं अर्थेपि च वर्तते। अविशिष्टम् अस्ति, समानम् अस्ति। तो शब्दे अर्थे च समान रूपेण काव्यत्व प्रयोजकस्य आस्वादोद्बोधकत्वस्य सत्वेन शब्दार्थौ काव्यम् इति प्राचीनैः उक्तम्। तो काव्यत्वस्य काव्यव्यवहारस्य प्रयोजकं वर्तते आस्वादस्य उद्बोधकता। एवं केचित् आहुः एवं वदन्ति आस्वादोद्बोधकत्वम् एव काव्यत्वस्य प्रयोजकं, काव्यपद व्यवहारस्य कारणं। केचित् वदन्ति तस्मात् शब्दार्थयोः काव्य शब्दवाच्यत्वं सिद्ध्यति। काव्यत्वं शब्दार्थ युगले वर्तते, शब्देपि वर्तते, अर्थेपि च वर्तते। इत्थं केचन आस्वादोद्बोधकत्वस्य काव्यत्व प्रयोजकतां वदन्ति। यह आस्वादस्य रसास्वादस्य उद्बोधकः अस्ति स काव्यपदेन वाच्यः। तत्शब्दोऽपि रसास्वादस्य उद्बोधकः भवति, अर्थोऽपि भवति। अतः द्वयोः काव्यत्वं वर्तते। अतएव शब्दार्थो काव्यम् इति प्राचीनैः उक्तम् इति आहुः केचन वदन्ति। एषां मतं खण्डयन् पण्डितराजः कथयति तत् न तन्न। आस्वादोद्बोधकत्वस्य काव्यत्व प्रयोजकतायाः कथनम् उचितं नास्ति। अयं नियमः नास्ति यत् यः रसास्वादस्य उद्बोधकः भवति स काव्यपदेन वाच्यः भवेत्। यदि एवं स्वीक्रियते
तदा रागः भवति। संगीत शास्त्रे विविधाः रागाः प्रतिपादिताः सन्ति। ते रागाः अपि आस्वादम् उद्बोधयन्ति, रसास्वादं जनयन्ति। तर्हि रागादिषु अपि काव्य व्यवहारः स्यात्, किन्तु रागे काव्य व्यवहारः प्राचीनैः न कृतः। केवले शब्दे यः शब्दः वाचकः लक्षकः व्यंजकः वा भवति, तस्मिन् शब्दे एवं तद्बोध्ये अर्थे च काव्यपदस्य व्यवहारः कृतः। रागः अपि रसव्यंजकः भवति। तस्मात् रागस्यापि काव्यपदेन ग्राह्यता वक्तव्या। रागेपि काव्यलक्षणस्य अतिव्याप्तिः स्यात् यदि आस्वादोद्बोधकत्वम् एव काव्यत्वस्य प्रयोजकं मन्यते। रागः अपि रसव्यंजकः भवति। अत्र प्रमाणं किं वर्तते? तो प्रमाणम् अस्ति ध्वनिकारादयः आनन्दवर्धनादयः ये सकलाः आलंकारिकाः सन्ति, ते सर्वे एकस्वरेण स्वीकुर्वन्ति। रागः रसविशेषस्य व्यंजकः भवति, श्रृंगारस्य करुणस्य, किन्तु रागेन रागस्य कश्चित् वाच्यः अर्थः नास्ति। तो रागस्यापि रसव्यंजकतायाः ध्वनिकारादि सकलालंकारिक सम्मतत्वेन, ध्वनिकारादयः ये सकलाः आलंकारिकाः सन्ति, आनन्दवर्धनादयः ये सर्वे अलंकार शास्त्रकाराः सन्ति, तैः ध्वनिकारादि सकलालंकारिकैः सम्मतत्वेन स्वीकृतत्वेन प्रकृते काव्यलक्षणकरण प्रसंगे लक्षणीयत्वापत्तेः रागस्यापि लक्षणीयत्वं स्यात्, लक्षणीयत्वस्य आपत्तिः स्यात्। तर्हि शब्दार्थो काव्यम् इति न वक्तव्यम्, शब्दार्थरागाः काव्यम् इति वक्तव्यं स्यात्। तो रागः अपि अत्र लक्षणीयः स्यात्, किन्तु रागस्य लक्षणीयता न भवति। रागः यः वर्तते स तु काव्यपदार्थात् बहिर्भूतः अस्ति। एवं आस्वादोद्बोधकत्वम् अकाव्यपदार्थेऽपि रागे अतिव्याप्तं वर्तते। तेन रसोद्बोधकत्वरूपेण हेतुना शब्दार्थयोः काव्यत्वं न वक्तुं शक्यते। अन्यथा रागस्यापि काव्यपदार्थत्वं वक्तव्यं। काव्यपदार्थत्वं रागस्य केनचिदपि आलंकारिकेन स्वीकृतं नास्ति। रागः काव्यं नास्ति। पुनः कथयति किंच किं बहुना अधिकं किम उच्यते।
नाट्यस्य यावन्ति अंगानि सन्ति गीतानि वाद्यानि अभिनयाः एते सर्वे पदार्थाः रसोद्बोधकाः सन्ति। वाद्येनापि रसोद्बोधः भवति, अभिनयैः अपि रसोद्बोधः भवति। तन्नाट्याङ्गानि यानि सन्ति तत्तेषां सर्वेषां नाट्याङ्गानां प्रायः तथात्वेन मने आस्वादोद्बोधकत्वेन रसव्यंजकत्वेन तत्वापत्तिः तत्वस्य काव्यत्वस्य आपत्तिः दुर्वारा एव स्यात्, दुर्निवारणीया स्यात् काव्यत्वापत्तिः। आस्वादोद्बोधकत्वम् एव यदि काव्यव्यवहारस्य कारणं मन्यते तर्हि रागेऽपि काव्यव्यवहारः स्यात्। एवं प्रायेण यावन्ति नाट्याङ्गानि सन्ति यद्यपि सर्वेषु नाट्याङ्गेषु रसोद्बोधकत्वं न भवति तथापि प्रायशः भवति, अतः प्रायशः इति पदं प्रयुक्तम्। प्रायशः प्रायेण सर्वेषामपि नाट्याङ्गानां रसोद्बोधकता भवति, अतः तेषु नाट्याङ्गेषु अपि काव्यत्वं स्यात्, अर्थात् काव्यव्यवहारः तत्रापि करणीयः स्यात्। सर्वाणि नाट्याङ्गानि अपि लक्षणीयानि भवेयुः काव्यलक्षणप्रस्तावे। एवं रागे नाट्याङ्गेषु च रसोद्बोधकत्वम् अस्ति, अतः तत्रापि काव्यत्वस्य अतिप्रसंगः स्यात्, अतिव्याप्तिः स्यात्। अतः एतत् कथनं समीचीनं नास्ति यत् रसोद्बोधसमर्थस्य एव अत्र लक्ष्यत्वम् इति। एतत् न वक्तव्यं रसस्य उद्बोधे यः समर्थः तस्य एव लक्ष्यत्वं वर्तते। लक्ष्यः स एव वर्तते यः रसोद्बोध समर्थः अस्ति। रसोद्बोध समर्थः शब्दः अस्ति, अर्थः अस्ति। तथैव रागः अपि वर्तते। एवं रसोद्बोध सामर्थ्यम् आदाय शब्दार्थयोः काव्यत्वं साधयितुं न शक्यते। एतेन रसोद्बोध समर्थस्य एव अत्र लक्ष्यत्वम् अस्ति, लक्षणीयत्वं वर्तते इति अपि अपास्तम्। एतेन रागे नाट्याङ्गेषु च अपि लक्षणीयत्वस्य आपत्त्या अतिप्रसंगेन एतेन रसोद्बोध समर्थः यः वर्तते तस्यैव लक्ष्यत्वम् अस्ति इति कथनं परास्तम्, खंडितं वर्तते।
अपि च पुनः पृच्छति कि काव्य पदम यत् वर्तते तस्य प्रवृत्ति निमित्तं काव्यत्वं भवति। यथा गो शब्दस्य प्रवृत्ति निमित्तं गोत्वं भवति। गवादि व्यक्ति रूपेषु अर्थेषु निष्ठा गोत्वादयः जातयः गवादि शब्दानां प्रवृत्ति निमित्तानि स्वीक्रियन्ते। शब्दस्य गो शब्दस्य गवादिषु अर्थेषु बोधनाय या प्रवृत्तिः भवति तस्याः प्रवृत्तेः निमित्तं गोत्वादि जातयः स्वीक्रियन्ते, प्रवृत्ति निमित्तानि स्वीक्रियन्ते। तथैव काव्य शब्दः अस्ति तो काव्य शब्दस्य प्रवृत्ति निमित्तं काव्यत्वं भवेत्। तत् काव्यत्वं काव्यपदस्य अर्थे भवेत्। यथा गो शब्दस्य प्रवृत्ति निमित्तं गोत्वं गो व्यक्तिषु भवति। तत्र पृच्छति काव्यपदस्य प्रवृत्ति निमित्तं, काव्यपदस्य प्रवृत्तेः निमित्तं यत् वर्तते काव्यत्वं, तत् काव्यत्वं भवतां प्राचीनानां मते शब्दार्थयोः व्यासक्तं वर्तते, प्रत्येक पर्याप्तं वा वर्तते। काव्यत्वं न केवले शब्दे अस्ति, न केवले अर्थे वर्तते, अपितु शब्दार्थ युगले, शब्दार्थ युग में काव्यत्वं वर्तते। तो काव्यत्वं किं व्याशक्तम् अस्ति, विशेष रूपेण आसज्य उभौ शब्दार्थौ आसज्य संबध्य स्थितं वर्तते। व्यासज्य वृत्ति वर्तते, अथवा प्रत्येक पर्याप्तम, प्रत्येकम पूर्णतया आप्तम पूर्ण वर्तते। प्रत्येकम वर्तते काव्यत्वम, शब्देपि काव्यत्वम अस्ति, अर्थेपि काव्यत्वम अस्ति। एवं यदि स्वीक्रियते तर्हि काव्यत्वम प्रत्येकम पर्याप्तम भवति। प्रत्येकम शब्दे अर्थे च पर्याप्तम भवति। यथा गोत्व धर्मः यः वर्तते स पूर्ण रूपेण सर्वासु गो व्यक्तिषु भवति। कृष्णायां गवी गोत्वं वर्तते पूर्ण रूपेण, एवं रक्ताजा वर्तते गौः, तत्रापि गोत्वं पूर्ण रूपेण अस्ति। अतएव कृष्णा गौः अपि केनचित् पीड्यते तर्हि गोहत्या भाग भवति। सह गोपीडाजन्य पाप भाग भवति। यदि गोत्वं
सर्वाः गो व्यक्तिः आसज्य तिष्ठेत् तदा तो सर्वासां गो व्यक्तीनां पीडने हनने वा पाप भाग भवेत्। एवं घटत्वं पटत्वं प्रत्येकं व्यक्तौ घटादि व्यक्तौ तिष्ठति त प्रत्येक पर्याप्तं ततु उच्यते। एकस्मिन्नपि घटे एकस्यामपि व्यक्तौ एकस्यामपि व्यक्तौ यः धर्मः विद्यते स प्रत्येक पर्याप्तम् अस्ति। एकः घटः यदि अस्ति तत्रापि घटत्वं वर्तते। तथैव यत्र पृच्छ्यते कि काव्यत्वं यत् अस्ति तत् शब्देपि वर्तते एवं च काव्यत्वं अर्थेपि वर्तते। शब्दार्थो काव्यम् अथवा शब्दार्थ युगले काव्यत्वं वर्तते इति प्रश्नद्वयं विधीयते। अत्र नैयायिकैः कश्चन पर्याप्ति नामकः कैश्चित् नैयायिकैः पर्याप्ति नामकः सम्बन्धः स्वीक्रियते। पर्याप्तिः तत्र पर्याप्तिः यः एकः सम्बन्धः अस्ति तत्सम्बन्धः यः भवति तस्य एकः सम्बन्धी प्रतियोगी भवति, अपरः सम्बन्धी अनुयोगी भवति। एवं वक्तुं शक्यते यत् यस्मिन् अर्थे प्रकारता भवति, यस्मिन् सम्बन्धिनी विशेषणता भवति अर्थात विशेषणं भवति, तत्संबंधी प्रतियोगी उच्यते। और यत्र विशेष्यता भवति तत्र तत् अनुयोगी उच्यते। यथा केनचित् उच्यते राज्यः पुरुषः, अत्र द्वौ सम्बन्धिनौ राजा पुरुषश्च। द्वयोः सम्बन्धः वर्तते स्वस्वामी भाव नामकः सम्बन्धः। षष्ठी विभक्त्या बोध्यः स्वस्वामी भावः सम्बन्धः। त अत्र राजा स्वस्वामी भाव सम्बन्धेन पुरुषे विशेषणं भवति। तो राजा अस्ति प्रतियोगी, पुरुषः उच्यते अनुयोगी। प्रतिः प्रयोगे पूर्वम यस्य योगः भवति, प्रति शब्दः पूर्ववाची, और पश्चात यस्य योगः भवति पश्चात यः उच्यते स अनुयोगी एवमपि सरलतया ज्ञातुं शक्यते। उच्यते अस्माभिः दण्डेन घटः, तत्र दण्डः प्रतियोगी अस्ति, घटः अस्ति अनुयोगी। यदि उच्यते कि घटस्य कारणं दण्डः अस्ति तर्हि घटः एव प्रतियोगी भवति। एवं द्वितीयादयः विभक्तयः यस्मात् भवन्ति तद्बोध्यः अर्थः प्रतियोगी भवति। एवं प्रथमान्तद्वयं यत्र भवति तत्रापि
विशेषणवाचकः शब्दः प्रतियोगी उच्यते। यथा नीलः घटः तन्नीलः प्रतियोगी घटः अनुयोगी वर्तते। एवं स्वस्वामी भावादयः यथा संबंधाः सन्ति तथैव पर्याप्ति नामकः संबंधः वर्तते। तर्हि घटत्वं घटादिषु पर्याप्ति संबंधेन वर्तते। अन्येषां मते पर्याप्ति ही अपि संबंधान्तरं नास्ति, अपितु समवायादयः एव संबंधाः वस्तुतः सन्ति। घटत्वस्य घट व्यक्त्या समवायः एव संबंधः। अत्र विचारणीयं वर्तते कि धर्मः यः भवति स एकः व्यासज्य वृत्तिः विशेषेण आसज्यजः वर्तते। स एव व्यासक्त इति शब्देन यत्र प्रतिपादितः अस्ति। एवं यः प्रत्येकं तिष्ठति सः प्रत्येक पर्याप्तम् इति उक्तम्। तर्हि व्यासक्तत्वं व्यासज्य वृत्ति धर्मः वा किम् अस्ति तद् विषये उक्तम् अस्ति। यत् यस्य पर्याप्ति संबंधस्य अनुयोगिनी एकत्वं भवति। यथा घटत्वं घटे वर्तते, तो घटत्वम् अस्ति प्रतियोगी। घटः वर्तते अनुयोगी। घटत्ववान् घटः अस्ति। तर्हि घटत्वनिष्ठा या वर्तते प्रतियोगिता, तो एवं वक्तुं शक्यते घटत्व प्रतियोगिका या पर्याप्ति ही वर्तते, तस्याः पर्याप्तेः अनुयोगिता एकत्वावच्छिन्ना भवितुम् अर्हति। यतो हि एकस्मिन्नपि घटे घटत्वं तिष्ठति, किंतु द्वित्वं वर्तते, द्वित्व संख्या। तद्वित्व संख्या द्वयोः घटयोः तिष्ठति, तद्वित्वं वर्तते प्रतियोगी। तर्हि द्वित्व प्रतियोगी का या वर्तते पर्याप्ति ही, तस्याः अनुयोगिता या भवति सा केवले घटे एकस्मिन् घटे न भवति, अपितु घटद्वये भवति। अतः घटयोः द्वित्वं भवति। अतः घटद्वय निष्ठा या प्रति अनुयोगिता भवति सा एकत्वानवच्छिन्ना भवति। एवं काव्यत्वं यदि प्रतियोगी मन्यते, प्रतियोगी अस्ति,
तो काव्यत्वं पर्याप्ति संबंधेन यदि शब्दार्थद्वये तिष्ठति तथा शब्दार्थद्वय निष्ठा अनुयोगिता एकत्वेन अवच्छिन्ना भवितुं नार्हति। किंतु यदि काव्यत्वं मन्यते कि शब्देपि भवति अर्थेपि भवति तर्हि काव्यत्व प्रतियोगिक पर्याप्ति ही या वर्तते तस्याह अनुयोगी शब्दः अथवा यः अर्थः वर्तते तन्निष्ठा अनुयोगिता एकत्वेन अवच्छिन्ना वक्तुं शक्यते कि एकस्मिन् शब्दे अस्मिन् शब्देपि काव्यत्वम् अस्ति तत्रापि काव्यत्वं वर्तते। एवं रसचंद्रिकायां विचारितम् अस्ति, किंतु सरल रूपेण यत्र ज्ञातुं शक्यते यह धर्मः समूह वृत्तिः भवति, समूहे तिष्ठति, घट पटो भयस्मिन् तिष्ठति, स द्वित्व रूपः धर्मः व्यासक्तः उच्यते, व्यासज्य वृत्ति उच्यते। किंतु घटत्वं प्रत्येकं घटे भवति न तु घट समूहे, घटद्वये घटत्रये वा। अतः घटत्वं वर्तते प्रत्येक पर्याप्तम्। तर्हि पंडित राजा पृच्छति कि काव्यपदस्य प्रवृत्ति निमित्तं शब्दार्थयोः व्यासक्तं वर्तते, व्यासज्य वृत्त्या वर्तते, अर्थात शब्दार्थ युगले काव्यत्वं तिष्ठति, शब्दार्थो भयस्मिन् काव्यं तिष्ठति, अथवा प्रत्येकं तिष्ठति, प्रत्येकं शब्देपि काव्यत्वम् एवं च अर्थेपि काव्यत्वम्। तत्र यदि प्रथमः पक्षः स्वीक्रियते काव्यपद प्रवृत्ति निमित्तं शब्दार्थयोः व्यासक्तं वर्तते, व्यासज्य वृत्त्या तिष्ठति शब्दार्थयोः, तर्हि कथयति नाद्यः। तो आद्यः पक्षः स्वीकर्तुं न शक्यते। तत्र किं कारणम्? यदि काव्यत्वं व्यासज्य वृत्ति तदा काव्यत्वं केवले शब्दे न भवेत्, केवले अर्थे न भवेत्, अपितु शब्दार्थद्वये भवेत्। तदा यह व्यवहारः भवति अयं श्लोकः काव्यं वर्तते। तो अयं श्लोकः काव्यम् अस्ति, तो श्लोकस्तु शब्दरूपः भवति। तर्हि काव्यपदस्य व्यवहारः श्लोकरूप शब्दांशेऽपि दृश्यते, किंतु भवता काव्यत्वं तु केवले श्लोकरूप शब्दांशे न स्वीक्रियते, केवले अर्थांशे न स्वीक्रियते। तर्हि सार्वजनीनः सर्वजन प्रसिद्धः यः व्यवहारः वर्तते श्लोकः काव्यम्
कि भवतः अयम श्लोकः काव्यम वर्तते, तो शब्दांशे काव्य पदस्य यह व्यवहारः अस्ति सो संगतः स्यात्, स असंगतः भवेत्। एवं व्यवहार अनिष्टः व्यवहारः स्यात् कि श्लोक वाक्यम काव्यम नास्ति। यथा द्वौ घटौ स्तः, एकः कृष्णघटः एकः रक्तः घटः, तत्र व्यवहारः भवति इमौ द्वौ, तद्वित्वं हि तत्र न कृष्णे घटे अस्ति न रक्ते घटे वर्तते, अपितु घटद्वये वर्तते द्वित्वम्। अतः एकः यः वर्तते कृष्णघटः स न उच्यते कि अयं कृष्णघटः द्वौ अथवा अयं रक्तघटः द्वौ इति न उच्यते। तो यथा एकः घटः द्वौ इति वक्तुं न शक्यते, तथैव एकः यः वर्तते शब्दांशः शब्दः स काव्यम् इति वक्तुं न शक्यते। अतः श्लोकः काव्यम् इति सार्वजनीनः व्यवहारः अस्तं गच्छेत्। एवं काव्यत्वं शब्दार्थ युगले स्वीकर्तुं न शक्यते। तन्न द्वितीयः एकस्मिन् पद्ये एको न द्वौ इति व्यवहारस्य इव श्लोकवाक्यं न काव्यम् इति व्यवहारस्य आपत्तेः। इति व्यवहारस्य आपत्ति स्यात्, प्राप्ति स्यात्। यथा उच्यते एकः घटः द्वौ नास्ति, द्वौ न इति न उच्यते, तथैव श्लोकवाक्यं काव्यं न इति व्यवहारः अनिष्टः व्यवहारः स्यात्। इष्टः व्यवहारस्तु वर्तते शब्दांशेऽपि काव्य व्यवहारः भवति। अतः काव्यत्वं शब्दार्थयोः व्यासज्य वृत्तिः वर्तते इति वक्तुं न शक्यते। पुनः उच्यते न द्वितीयः। यदि द्वितीय पक्ष स्वीक्रियते, काव्यत्वं प्रत्येक पर्याप्तम् अस्ति, प्रत्येक पर्याप्तत्वं तत्र वर्तते, तर्हि श्लोक रूपः यः शब्दः वर्तते तो श्लोक रूप शब्दांशेऽपि काव्यत्वम् अस्ति। एवं तस्य अर्थः यः वर्तते तो तदर्थ रूपांशेऽपि काव्यत्वं वर्तते। तो काव्यत्वं श्लोकेऽपि वर्तते, शब्देऽपि वर्तते, अर्थेऽपि। तो एकस्मिन् एव श्लोके काव्यद्वयस्य व्यवहारः स्यात् कि शब्दांशे एकं काव्यम्, अर्थांशे च एकं काव्यम्।
तो अयम श्लोकः इदम द्वे काव्ये शून्यं वासगृहं विलोक्य इति श्लोकः यह वर्तते। तो श्लोक रूप शब्दांशे स्थितं काव्यत्वम् आदाय एवं च तदर्थांशे विद्यमानं एक पर्याप्तं काव्यत्वम् शून्यं वासगृहं विलोक्य इति द्वे काव्ये एवं व्यवहारः स्यात्, किंतु एवं न भवति कि एकः श्लोकः द्वे काव्ये इति व्यवहारः नास्ति। तो एकस्मिन् पद्ये काव्यद्वयस्य व्यवहारस्य आपत्तेः प्राप्तेः न द्वितीयः। द्वितीयः इत्थं काव्यपदस्य प्रवृत्ति निमित्तं काव्यत्वं न शब्दार्थयोः व्यासज्य वृत्तिः नापि च प्रत्येक पर्याप्तं वर्तते। घटत्वं यथा रक्तघटेपि भवति कृष्णघटेपि भवति तदा उच्यते इमौ घटौ। यतो हि घटत्वं पर्याप्त रूपेण घट शब्दस्य प्रवृत्ति निमित्तं घटत्वं पूर्ण रूपेण श्याम घटेपि वर्तते रक्त घटेपि वर्तते। एवं व्यासक्तत्वं काव्यत्वे नास्ति। काव्यत्वगतं व्यासक्तत्वं किं वर्तते? तो एकत्वा नवच्छिन्नानुयोगिताक पर्याप्ति प्रतियोगित्वं यस्मिन् भवति तद व्यासज्य वृत्ति उच्यते। तर्हि शब्दार्थयो शब्दार्थद्वये या अनुयोगिता अस्ति सा एकत्वेन अवच्छिन्ना नास्ति अपितु द्वित्वेन अवच्छिन्ना वर्तते। तो एकत्वेन अनवच्छिन्ना यस्याह अनुयोगिता भवति तादृशी या वर्तते पर्याप्तिः पर्याप्ति संबंधः तस्य प्रतियोगी व्यासज्य वृत्ति यथा द्वित्वम्। किंतु एकत्वा वच्छिन्न यस्य अनुयोगिता एकत्वेन अवच्छिन्ना भवति यस्याह अनुयोगिता एकत्वेन अवच्छिन्ना भवति तादृशी या वर्तते पर्याप्तिः तस्याह प्रतियोगी धर्मः प्रत्येक पर्याप्तम इति प्रत्येक पर्याप्तः उच्यते। यथा घटत्वम् एकस्मिन् घटे तिष्ठति तो घटत्वं तु प्रतियोगी वर्तते तो पर्याप्ति संबंधेन तत्र तिष्ठति। तो घटः अस्ति अनुयोगी तत्र अनुयोगिता
तत्र एकत्वं वर्तते, अतः एकत्वावच्छिन्नानुयोगिता घटे वर्तते। तादृश अनुयोगिता काजा भवति पर्याप्ति तस्य प्रतियोगी घटत्वं भवति। एवं प्रत्येक पर्याप्तम व्यासक्तम इत्यस्य लक्षणम एवं वक्तुं शक्यते। प्रत्येक पर्याप्तम किम तर्हि एकत्वावच्छिन्नानुयोगिताक पर्याप्ति प्रतियोगी प्रत्येक पर्याप्तम और एकत्वानवच्छिन्नानुयोगिताक पर्याप्ति प्रतियोगी व्यासक्तम व्यासज्य वृत्ति। अस्तु अभिप्रायः अयमेव वर्तते। यदि शब्दार्थयोः काव्यत्वं स्वीक्रियते तर्हि अनिष्टः व्यवहारः भवति। श्लोकवाक्यं काव्यं न यथा एकः द्वौ इति न व्यवह्रियते। यदि प्रत्येकं काव्यत्वं स्वीक्रियते शब्देपि अर्थेपि घटत्वादिवत् तदा तु एकस्मिन्नेव श्लोक रूप शब्दांशम् आदाय अर्थ रूपम अंशम् आदाय काव्यद्वयस्य व्यवहारः स्यात्। अतः शब्दार्थौ काव्यम् इति न वक्तव्यम्। शब्द विशेषः एव काव्यम् इति वक्तव्यम्। तस्मात् वेद शास्त्र पुराण लक्षणस्य इव, तो वेद शास्त्रादीनामपि पुराणादीनामपि लक्षणानि यथा शब्द पराणि सन्ति। शब्द विशेषः एव वेदः, शब्द विशेषः एव पुराणम्, शब्द विशेषः एव व्याकरणम्। सूत्राणि यानि सन्ति तानि व्याकरणपदेन उच्यन्ते। यदि शब्द विशेषं कश्चित् न पठति, केवल वेदस्य अर्थं जानाति तर्हि अपूर्वोत्पत्तिः न भवति, अभ्युदयः न भवति। अतः अर्थ विशिष्ट विशेष प्रतिपादकः शब्दः वेदः, अर्थ विशेष प्रतिपादकं पादकः शब्दः पुराणम् इति वेद शास्त्र पुराण लक्षणस्य इव काव्य लक्षणस्यापि शब्द निष्ठता एव उचिता। कि काव्य लक्षणं यत् वर्तते तत् शब्द निष्ठम एव अस्ति, शब्द निष्ठता एव तत्र वक्तव्या। तर्हि रमणीयार्थ प्रतिपादक शब्दत्वं यत् लक्षणं वर्तते तत्तु शब्दनिष्ठम् एव अस्ति, न तु शब्दार्थनिष्ठम्। इत्थं पंडितराजेन प्राचीनानां काव्यलक्षणे शब्दार्थो इति यत् निवेशितं तस्य खंडनं कृतम्। याः उक्तयः पंडितराजेन दत्ताः तासां खंडनं
पश्चात तनैः टीकाकारैः रसगंगाधरस्य टीकाकारैः कृतम्। गंगाधर शास्त्री प्रभृति भी कृतम्। पंडित राजा कथयति काव्य शब्दस्य शब्दार्थ युगले शक्ति ही नास्ति, अत्र प्रमाणम नास्ति। तर्हि नागेश भट्टः वदति मर्म प्रकाशे तदधीते तद्वेद इत्यादि पाणिनि सूत्रम वर्तते। एवं प्रदीपादि ग्रंथः अस्ति तत्र व्याकरणत्वं व्यासज्य वृत्ति एव स्वीकृतम्। अध्ययनं शब्दस्य वेदनं ज्ञानम अर्थस्य भवति। कथम प्रमाणम नास्ति? वेदत्वम अपि शब्दार्थयोः एव व्याशक्तम्। तो शब्दार्थ यथा वेदादीनां शब्दार्थ विशेष युगले एव शक्ति तदधीते तद्वेद इत्यनेन बोध्यते, तथैव काव्यपदम् अपि शब्दार्थयोः संकेतितम् अस्ति। तदधीते तद्वेद इति सूत्रं प्रमाण रूपेण उपन्यस्यन्ति इति विद्वांसः। महाकवयः ये सन्ति माघादयः शब्दार्थो इति वदन्ति। शब्दार्थो सत्कविरिव द्वयं विद्वान् अपेक्षते। वागर्थाविव संपृक्तौ तो वागर्थौ इव द्वन्द्वेन तत्र निर्देशः वर्तते। काव्यं श्रुतं अर्थो न ज्ञातः इति व्यवहारेण पंडित राजा साधितवान् यत् काव्यत्वं शब्द विशेष निष्ठं वर्तते। किन्तु एते विद्वांसः वदन्ति यत् पंडित राजेन अयमपि व्यवहारः द्रष्टव्यः कि काव्यं बुद्धं काव्यं ज्ञातं तर्हि ज्ञान विषयता मुख्य रूपेण अर्थस्य भवति। तो काव्यात् अर्थो अवगम्यते इति व्यवहारः भवति, किन्तु काव्यं बुद्धम् इत्यपि व्यवहारः भवति। तो काव्यं श्रुतम् इति व्यवहारः एवं च काव्यं बुद्धम् इति व्यवहारः। तो व्यवहारद्वयं शब्दार्थयोः काव्यत्वं साधयति। व्यासज्य वृत्ति काव्यत्वं वर्तते। इत्थं काव्यपदस्य शब्दार्थ युगले शक्तिः नास्ति इति यदुक्तं तत् निराकृतं भवति। तदधीते तद्वेद इति सूत्रं तत्रत्यं महाभाष्यं प्रमाणं वर्तते। एवं काव्य शब्दस्य मुख्यार्थः शब्दार्थ युगलम्, किन्तु यत्र शब्दार्थ युगल रूपः अर्थः बाधितः तत्र लक्षणया शब्द रूपः अर्थग्राह्यः। कि काव्यं श्रुतं तत्र काव्यपदं लक्षणया शब्द रूपम अर्थम बोधयति। काव्यं मया सम्यक् बुद्धम् अत्र काव्यपदम् अर्थरूपम अंशं बोधयति।
इत्थम एते व्यवहाराः लक्षणया उपपादनीयाः। लक्षणायाः अभावे तेन उत्तरम दत्तम आसीत् यत् मुख्यार्थता एव शब्दार्थ युगलस्य नास्ति इति उक्तम्। आस्वादोद्बोधकत्वं काव्यत्व प्रयोजकं ये स्वीकुर्वन्ति तेषामपि मते रागादिषु अतिव्याप्तिः नास्ति, यतो हि शब्दार्थयोः तत्र निवेशः कृतः वर्तते। शब्दार्थो तो रागः यः वर्तते स वाचकः शब्दः नास्ति। नाट्यांगानि अर्थरूपाणि भवन्ति, केवलं शब्दरूपाणि न भवन्ति प्रायेण। अतः शब्दार्थयोः सन्निवेशेन तत्र अतिव्याप्तिः न भवति। इत्थं शब्दार्थयोः काव्यत्वं साधितं पश्चात्तनैः टीकाकारैः। किंतु पश्चात्तनाः ततोपि अर्वाचीनाः रसचंद्रिकादयः टीकाः जाताः, तत्र पंडितराजस्यैव मतं समर्थितं वर्तते। तैः उक्तं कि तदधीते तद्वेद इत्यस्य यदि सूक्ष्मतया विचारः क्रियते तो भगवान् भाष्यकारः व्याकरणत्वं शब्देपि स्वीकरोति अर्थेपि स्वीकरोति। व्यासज्य वृत्तिता कथम लभ्यते यत्र, यतो हि सूत्रम अपि यदीयानः वैयाकरणः इति उच्यते, एवं च सूत्रार्थं जानन् अपि वैयाकरणः इति उच्यते। एतेन व्याकरणत्वस्य वेदत्वस्य च प्रत्येक पर्याप्तता लभ्यते, न तु व्यासज्य वृत्तिता। एवं काव्यं बुद्धम् अत्र बोधस्तु शब्दस्यापि भवति, अतः शाब्दबोधार्थकः तत्र श्रुधातु स्वीकरणीयः कि काव्यं श्रुतं बुद्धम् इत्यादयः अनेके विचाराः सन्ति, किन्तु मूलम् अत्र विचार्यते। गंगाधर शास्त्री प्रभृति भी उक्तं कि यदि शब्दार्थो शब्दांशे एव काव्यत्वं भवेत् तर्हि अर्थगतानाम् अलङ्काराणां निरूपणस्य का आवश्यकता, यत्र काव्यत्वं नास्ति। किन्तु एतत् कथनं समालोचितं रसचन्द्रिकायां कि यत् केवलः शब्दः यदि काव्यविशेषत्वेन स्वीकृतः स्यात् तर्हि तु अर्थगतानाम् अलङ्काराणां निरूपणम् असङ्गतं भवेत्। किन्तु तथा नास्ति। अर्थः तत्र विशेषणत्वेन वर्तते। अर्थरूपे विशेषणे अलङ्कृते सति शब्द विशेष रूपः काव्यम् अपि अलङ्कृतं भवति। यथा गौः अस्ति, तस्य पुच्छं यदि अलङ्क्रियते तर्हि गौः एव अलङ्कृता भवति इत्यादयः अनेके विचाराः सन्ति।